ओम श्री परमात्मने नमः। अथ पंचोदशोऽध्याय। श्रीभगवान् उवाच ऊर्ध्वमूलमनशाखम् अश्वस्थं प्राहुरवयं छन्दांसि यस्य पर्णानि यस्य वेद स वेदवित् अधश्चोर्ध्वप्रसृतात् शाखाः गुणप्रवृद्धा विषया प्रवालाः अध्वच मूला न्यनुसन्ततानि कर्मानुबन्धी निमनुष्यलोकी न रूपलभते तथोपलभते नान्तो न चार्दी न च संप्रतिष्ठा अध्वचमेन सुविरूढमूलं मगशस्त्रेण दृढ्वेन चित्वा तत्पदतत्परिमार्गतत्त्वं यस्मान्न गन्ता न निवर्तन्ति भूया तमेव चाज्ञं पुरुषं प्रपद्ये यतः प्रवृत्ति प्रसुता पुराणी निर्माममोहजितसङ्गदोष अध्यात्मनित्या निवृत्तिकामा द्वन्द्वेव मुक्ता सुखदुःखसंजे गच्छन्तमूढा पदमं वयन्तत् न तद्भावते सूर्यो न शशाङ्को न पावक यद्गत्वा न निवर्तन्ते तद्वाम परमं मम ममेवांशो जीवलोके जीवभूतसनातना मम षष्ठानि इन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यज्ञवाप्नोति यच्चात्कृतक्रान्मतीश्वरं गृहीत्वे तानि सय्यानि वायुर्गन्धानि वाशयात् श्रोत्रं चक्षुपर्षणं च रसनं घ्राणमेव च अधिष्ठाय मनश्चाय विषयानुपसेवते उत्क्रामन्तं स्थितं व्यापी भुजान्वन्वा गुणात्वितं विमूढानानुपच्छन्ति पच्छन्ति ज्ञानचक्षुष यतन्तो योगिनश्चैव पश्यन्त्यात्मत्वव्यवस्थितं यतन्तोऽप्यकृतात्मानो नैनं पश्यन्ति चेतसां यदादित्यं गतं तेजो जगत्वा सयतेऽखिलं यच्चन्द्रमासि यच्चाग्नौ तत्तेजो विद्धि मामकं गामाविश्य च भूतानि धारमयं मोजसा पुष्पामि चोषधी सर्वा सोमो भुक्ता रसायन अहं वैश्वो नरो भुक्ता प्राणिनां देहमाश्रिता प्राणापानसमायुक्त पचामन्नं चतुर्विधं सर्वस्वचाह हृदि सन्निविष्टो मतस्मृतिज्ञानमोहं च वेदे च सर्वरहवेदवेदो वेदान्तकृत्वेद्वेद वेद चाहं दामिनं पुरुषं लोकं क्षरक्षाक्षर एव च क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते उत्तमं पुरुषसत्त्वं परमात्मेतु दाहतः यो लोकत्रयमाविश्य बिभर्तस्य वेय ईश्वर यक्ष्माक्षरं मतितोऽहं हमक्षरादपि चोत्तम अतोऽस्मि लोकवेदे च प्रथितः पुरुषोत्तम यो मामेव सम्मूढो जानाति पुरुषोत्तमं स सर्वविद्यजति मां सर्वभावेन भारत इति गृहोक्तं शास्त्रमितं मुक्तमयानदम् एतबुद्धबुद्धाक्त्वा बुद्धिमान् स्यात् सा कृतकृत्यस्य भारत। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे पुरुषोत्तम योगो नामे पंचोदश अध्याय। हरे नमः हरे नमः हरे नमः।